वेलकम टू 24 स्पॉट न्यूज़।ॐ दिव्य बौधका यमहा, ओम, ओम दत्तगौरवे यमहा, ओम और वैच्छा समलोचता यमहा, ओम ज्ञान स्वरूपाय यमहा, ओम सुवर्ण दत्तलक्ष्मीदार दत्त दीक्षा धारा यमहा, ओम माल्या द्रिललया यमहा, ओम चेवुरिवासा यमहा।

ஓம் சங்கல்பாத்திரேஷாய் கிருத்தியாய நம ஓம் ஸ்ரீராமூத்தி நம ஓம் ஸ்ரீமாத்திரே நம ஓ கோடிக்கப் பலாவணியோ குமரிக்கா நம ஓம் பாவகாய ஓ பரபிரத்மி நம ஓ நம ஓம் கோலகவிலாசே நம ஓம் ஜித்தச்சந்திர ஓம் பராயே நம ओ भक्त जापत्तिवर्धि नम ओम अभीष प्रदाय नए नम ओ गोलोक बालिशिरोजोद्भव द्वादश वर्षिण्ये नम ओं भक्ति साध्याय नम ओ प्रेम सुलभा नम ओ्यवर्ण मरणे सुवर्णरजत स्रजा चंद्रिमे लक्ष्मीद मह मह जातव लक्ष्मण यस्याम् हिरण्यमन्यम् विन्दे यङ्गम्यम् विन्दे यङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् मृगमध्याम् प्रबोधिने श्रियम् देवे दे। पुपहक्वये श्रेर्मा देवे विशताम् सांसो आस्मिताम् हिरण्यप्रापर्द्रान् ज्वलन्ति तृप्तान् अर्पयन्ति पद्मे स्थिताम् पद्मवर्णाम् तानिभो पक्ष्मये श्रियम् चन्द्राम् प्रभासात् विषसात् कलन्ते श्रियम् लोके देव कृष्णामुद्राम् ताम् पद्मिदेवे शरण माम् प्रबन्धे अलक्ष्मीर्वे नश्यता त्वा मृगे आदित्यवर्णे तपसौ वनस्पतिस्तव वृक्षोधमिन्वः तस्य फलानि तपसानुगन्तु मायान्तरायास्य भाह्य अलक्ष्मेः उपैतु माम् देव सख कीर्तिस्य मनुरासः रार्भूतोऽस्मि रास्मि कीर्तिवृद्धिम् ने ओम् भिर ॐ म्यहम् अभूतिमसमृद्धिञ्च सर्वान् इन्दुदमे गृहात् नन्दद्वारा दुरादर्शा च पुष्टात् करीषिणे ईश्वरेकम् सर्वभूतानाम् काविहोपह्वये श्रियम् राजादिराजाय प्रसख्य साहिने नमो वयम् वै श्रवणाय कुर्महे समेकामाङ्कामकामाय भक्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय మహారాజా య ఇప్పుడు అందరం కూడా చంద్రబాబు నాయుడు గారిని అందరు లేచి నుంచోండి చేతులు ఇట్లా పెట్టిన ఆశీర్వచన ఇవ్వాలి మనం అందరం కూడా అందరు లేచి నుంచోండి రెండు చేతులు ఇట్లా పెట్టండి నేను చెప్తాను అందరు పలకండి భగవాన్ శ్రీ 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 రామదూత స్వామి వారి రామదూత స్వామి సంపూర్ణ అనుగ్రహంతో శ్రీ నారా చంద్రబాబు నాయుడు గారు దంపతులు సకుటుంబస్య వీరి దంపతులు దీర్ఘాయుష్మాన్ భవులై దీర్ఘాయుష్మాన్ దీర్ఘాయుష్మాన్ భవులై దీర్ఘాయుష్మాన్ దీర్ఘాయుష్మాన్ భీర్ఘాయుష్మాన్ ఆరోగ్యవంతులై అదృష్టవంతులై సత్యవాక్ పరిపాలకులై సత్ప్రవర్తనా పరులై ధర్మనిష్టాగరిష్ఠులై నానుగుణ సంపన్నులై సుఖులై నవయవని సిద్ధులై శాశ్వత శాశ్వత శ్రీనివాసులై శ్రీనివాస కోట్లాధినేతలై పరిపాలనా దక్షులై అఖండ రాజకీయ భవిష్యత్తు ఉండి వీరు ఆయురారోగ్యములతో వర్ధిల్లారని భగవాన్ శ్రీ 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 రామదూత స్వామి వారి సంపూర్ణ అనుగ్రహం ఉండాలని కోరుతూ శతమానం పురుష శతేంద్రియ ఆయుషేవేంద్రియే ప్రతి తో తు తస్తు శుభం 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 जय बोलो भगवान भगवान् श्रीरामदूतस्वामि वारिकी जय सहस्रशीर्ष पुरुषः सहस्राक्षसहस्रपात् स भूमि विश्वतो वृत्वा अत्यतिष्ठ दशाङ्कुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्य जानः यदन्नेनातिरोहति एतावानस्य महिमा अतोद्यायागुश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृत श्रीपादभूतो

yeah शमनीया समा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् आहुनेयं शिवात्मजं पार्वतीतनयं वन्दे सुब्रह्मण्यं परात्परम् ॐ नमो भगवते स्कन्धाय नमस्ते अस्तु भगवन् कार्तिकेयाय कलाधराय शनीगर्भाय परीश्वराय स्वामिनाथाय पार्वतीप्रियनन्दनाय तारकासुरसंहारकाय शक्तिधराय सर्वेश्वराय श्रीसुब्रह्मण्येश्वराय नमः नमो गुहाय च षण्मुखाय च नमो द्विषन्नेत्राय च दिशद्भुजाय च किवाहनाय च रूपलावण्यविग्रहाय च नमो भक्तवत्सलाय च कुमाराय च नमो अप्रमत्ताय च प्राज्ञाय च नमो विशाखाय च पिङ्गलाय च नमो अव्ययाय चाक्षयाय चा -चा च चा नमो अग्निजन्मने च वेदगर्भाय च नमो अमितविक्रमाय च रक्षोबलविमर्धनाय च नमः च ब्रह्मण्याय च नमो नमः नमो भवाय च भवहरणाय च नमो अमृताय च चतुराय च नमो अच्युताय च अप्रमेयाय च नमः श्यामकन्दराय च ज्ञानपञ्जराय च नमश्चिन्नपातकाय चिदानन्दाय च नमो नमः नमः प्राणाय ouais च प्राणायामपरायणाय च नमवोजस्विने च शरण्याय च नमो तेजोनिधये च त्रिगुणातीताय च नमो ज्योतिर्मयाय च जगद्वन्द्याय च नमो विद्याधराय च महागुरवे च नमो नमः नमो दिव्याय च वेदविदे च नमो दानप्रियाय च ध्याननिष्ठाय च नमो यो योगगम्याय च योगाधीशाय च नमो विषघ्वराय च बाध्यवर्धनाय च नमः शिवस्वामिने च गणस्वामिने च नमो नमः नमो अमरस्तुत्याय चापराधिचाय च नमो अन्तर्यामिने च परमात्मने च